हरये नमः गुरुवायूरप्पा चरणं नारायण अखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा दशकं 32 मत्स्यावतारं पुरा हयग्रीवमहासुरेण षष्ठान्तरान्धोत्यदकाण्डकल्पे नित्रोन्मुखब्रह्ममुखात् कृतेषु वेदेष्वतिः स किलमस्य रूपं सत्यव्रतस्य त्रमिलादिबर्धुः नतिजले दर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यदाः कश्चन बालमीनः क्षिप्तं जले त्वां सकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वैर्भैरहोभिः कलशीं च कूपं वापीं शरश्चानशिषे विभो त्वं योगप्रभावाद् भवदाज्ञयैव नीतस्तदस्त्वं मुनिना भयोतिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते द्वदुग्धेहनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धम् अपारवारिणि उत्कूर्णमानः शरणं ययौ त्वाम् तरां त्वद्दाते शकरीम् अवाप्तां नौरूपिणीमारुरुगस्तथा ते तत्कम्बकम्ब्रेषु च देषु भूयः त्वम् अम्बुधेराभिरभूर्महीयान् जशाकृतिं योजनलक्षदीर्घां तथा नमुच्चैस्तरतेजसं त्वाम् निरीक्ष्य दुष्टा मुनयस्तु दक्त्या त्वतुङ्गशृङ्गे धरणीं पपन्तुः आकृष्टनौघो मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं शोभदिषन्नचारीः कल्पावधौ सप्तमुनीन् पुरोव प्रस्ताव्य सत्यव्रतभूमिभं त्वं वैवस्वदाख्यम् अनुमादधानः क्रोधात् हयग्रीवमभिद्रुतो भूः स्वधुङ्गशृङ्गक्षतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृते तदानः प्रभञ्चनागारपते प्रभाया हरये नमः गुरुवायूरप्पा चरणं नारायण अखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।